आदौ राम तपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेही हरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिर्दलनं समुद्रतरणं लङ्कापुरीदाहनं पश्चाद् रावणकुम्भकर्णहननम् इत्तद्धि रामायणम्। आदौ राम तपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेही हरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिर्दलनं समुद्रतरणं लङ्कापुरीदाहनं पश्चाद् रावणकुम्भकर्णहननम् इत्तद्धि रामायणम्। आदौ राम तपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेही हरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिर्दलनं समुद्रतरणं लङ्कापुरीदाहनं पश्चाद् रावणकुम्भकर्णहननम् इत्तद्धि रामायणम्। आदौ राम तपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेही हरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिर्दलनं समुद्रतरणं लङ्कापुरीदाहनं पश्चाद् रावणकुम्भकर्णहननम् इत्तद्धि रामायणम्। आदौ राम तपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेही हरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिर्दलनं समुद्रतरणं लङ्कापुरीदाहनं पश्चाद् रावणकुम्भकर्णहननम् इत्तद्धि रामायणम्। आदौ राम तपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेही हरणं जटायुमरणं सुग्रीवसम्भाषणं बालीनिर्दलनं समुद्रतरणं लङ्कापुरीदाहनं पश्चाद् रावणकुम्भकर्णहननम् इत्तद्धि रामायणम्। आदौ राम तपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेही
हरणं जटायुमरणं सुग्रीवसम्भाषणम् बालीनिर्दलनं समुद्रतरणं लङ्कापुरीदाहनं पश्चाद् रावणकुम्भकर्णं हननम् इत्तद्धि रामायणम् आदौ रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणम् बालीनिर्दलनं समुद्रतरणं लङ्कापुरीदाहनं पश्चाद् रावणकुम्भकर्णं हननम् इत्तद्धि रामायणम् आदौ रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणम् बालीनिर्दलनं समुद्रतरणं लङ्कापुरीदाहनं पश्चाद् रावणकुम्भकर्णं हननम् इत्तद्धि रामायणम् आदौ रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणम् बालीनिर्दलनं समुद्रतरणं लङ्कापुरीदाहनं पश्चाद् रावणकुम्भकर्णं हननम् इत्तद्धि रामायणम् आदौ रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणम् बालीनिर्दलनं समुद्रतरणं लङ्कापुरीदाहनं पश्चाद् रावणकुम्भकर्णं हननम् इत्तद्धि रामायणम् आदौ रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणम् बालीनिर्दलनं समुद्रतरणं लङ्कापुरीदाहनं पश्चाद् रावणकुम्भकर्णं हननम् इत्तद्धि रामायणम् आदौ रामतपोवनादिगमनं हत्वा मृगं काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणम् बालीनिर्दलनं समुद्रतरणं
इत्तद्धि रामायणम् आदौ रामतपोवनादिगमनम् हत्वा मृगं काञ्चनम् वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणम् बालीनिर्दलनं समुद्रतरणं लङ्कापुरीदाहनम् पश्चाद्रावणकुम्भकर्णहननम् इत्तद्धि रामायणम् आदौ रामतपोवनादिगमनम् हत्वा मृगं काञ्चनम् वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणम् बालीनिर्दलनं समुद्रतरणं लङ्कापुरीदाहनम् पश्चाद्रावणकुम्भकर्णहननम् इत्तद्धि रामायणम् आदौ रामतपोवनादिगमनम् हत्वा मृगं काञ्चनम् वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणम् बालीनिर्दलनं समुद्रतरणं लङ्कापुरीदाहनम् पश्चाद्रावणकुम्भकर्णहननम् इत्तद्धि रामायणम् आदौ रामतपोवनादिगमनम् हत्वा मृगं काञ्चनम् वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणम् बालीनिर्दलनं समुद्रतरणं लङ्कापुरीदाहनम् पश्चाद्रावणकुम्भकर्णहननम् इत्तद्धि रामायणम् आदौ रामतपोवनादिगमनम् हत्वा मृगं काञ्चनम् वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणम् बालीनिर्दलनं समुद्रतरणं लङ्कापुरीदाहनम् पश्चाद्रावणकुम्भकर्णहननम् इत्तद्धि रामायणम् आदौ रामतपोवनादिगमनम् हत्वा मृगं काञ्चनम् वैदेहीहरणं जटायुमरणं सुग्रीवसम्भाषणम् बालीनिर्दलनं समुद्रतरणं लङ्कापुरीदाहनम् पश्चाद्रावणकुम्भकर्णहननम् इत्तद्धि रामायणम् आदौ रामतपोवनादिगमनम् हत्वा मृगं काञ्चनम्
वैदेही हरणं जटायुमरणं सुग्रीवसम्भाषणम् बाली निर्दलनं समुद्रतरणं लङ्कापुरी दाहनं पश्चाद् रावणकुम्भकर्ण हननम् इत्तद्धि